नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् किष्किन्धाकाण्डः प्रथमः सर्गः। रामविप्रलम्बावेशः। सता पुष्करिणीं गत्वा पद्मोत्पलजशाकुलां रामसौमित्रिसहितः विललापाकुलेन्द्रियः। तस्य दृष्ट्वैव तां हर्षाद् इन्द्रियाणि च कंपिरे। स कामवशमापन्नः सौमित्रिम् इदमब्रवीत्। सौमित्रे शोभते पम्पां वैदूर्यविमलोदकां पुल्लपद्मोत्पलवती शोभिता विविधैर्द्रुमैः। सौमित्रे पश्य पम्पायाः काननं शुभदर्शनं। यत्र राजन्ति शैलाभाः द्रुमासशिखरा इव। मां तु शोकाभिसन्तप्तम् आदयः पीडयन्ति वै। भरतस्य च दुःखेन वैदेह्याहरणेन च। शोकार्तस्यापि मे पम्पां शोभते चित्रकानना व्यवकीर्णा बहुविधैः पुष्पैः शीतोदका शिवा। नलिनैरपि सञ्चन्ना ह्यत्यर्थं शुभदर्शना। सर्पव्यालानुचरिता मृगद्विजसमाकुला। अधिकं प्रतिपाद्येतत् नीलपीतं तुषाद्वलं। द्रुमाणां विविधैः पुष्पैः परिस्तोमैरिवार्पितं। पुष्पभारसमृद्धानि शिखराणि समन्ततः। लताभिः पुष्पिताग्राभिः उपगूढानि सर्वतः। सुखानिलोऽयं सौमित्रे कालप्रचुरमन्मतः। गन्धवान् सुरभिर्मासः जातपुष्पफलद्रुमः। पश्य रूपाणि सौमित्रे वनानां पुष्पशालिनां। सृजतां पुष्पवर्षाणि तोयं तोयमुचामिव। प्रस्तरेषु च रम्येषु विविधा काननद्रुमाः। वायुवेगप्रचलिताः पुष्पैरवकिरन्ति गाम्। पतितैः पतमानैश्च पादपस्तैश्च मारुतः। कुसुमैः पश्य सौमित्रे क्रीडन्निव समन्ततः। विक्षिपन् विविधाशाखाः नगानां कुसुमोत्कचाः। मारुतचलितस्थानैः षट्पदैरनुगीयते। मत्तकोकिलसन्नादैः नर्तयन्निव पादपान्। शैलकन्दरनिष्क्रान्तः प्रगीत इव चानिलः। तेन विक्षिपतात्यर्थं पवनेन समन्ततः। अमी संसक्तशाखाग्राः ग्रथिता इव पादपाः। स एष सुखसंस्पर्शः वादिचन्दनशीतलः। गन्धमव्यावहन् पुण्यं श्रमापनयनोऽनिलः। अमी पवनविक्षिप्ताः विनदन्तीव पादपाः। षट्पदैरनुकूजद्भिः वनेषु मधुगन्धिषु गिरिप्रस्थेषु रम्येषु पुष्पवद्भिर्मनोरमैः। संसक्तशिखरा शैलाः विराजन्ते महाद्रुमैः। पुष्पसञ्चन्नशिखराः मारुतोक्षेपचञ्चलाः। अमी मधुकरोत्तंसाः प्रगीता इव पादपाः। सुपुष्पितांस्तु पश्येमान् कर्णिकारान् समन्ततः। हाडः प्रतिसञ्चन्नान् नरान् पीताम्बरानिव। अयं वसन्त सौमित्रे नानाविहगनादितः। सीतया विप्रहीणस्य शोकसन्दीपनो मम। मां हि शोकसमाक्रान्तं सन्तापयति मन्मथः। कृष्टप्रवदमानश्च मामाह्वयति कोकिलः। एष दाद्यूहो हृष्टः रम्ये मां वननिर्जरे। प्रणदन् मन्मथाभीष्टं शोचयिष्यति लक्ष्मण। श्रुत्वैतस्य पुरा शब्दम् आश्रमस्था मम प्रियां मामाहूय प्रमुदिता
परमं प्रत्यनन्दत एवं विचित्रापदगाः नानारावविराविणः वृक्षगुल्मलता पश्य सम्पतन्ति समन्ततः विमिश्राविहगाः पुंभिः आत्मव्यूहाभिनन्दिताः भृङ्गराजप्रमुदिताः सौमित्रे मधुरस्वराः अस्याकूले प्रमुदिताः शकुनाशङ्गशस्त्विक दाद्यूहरधिविक्रन्दैः पुंस्कोकिलरुतैरपि स्वनन्ति पातपाच्छेमे ममानङ्गप्रदीपनाः अशोकस्तबकाङ्कारः षट्पदस्वननिस्वनः मां हि पल्लवताम्रार्चिः वसन्ताग्निप्रतक्ष्यति न हि तां सूक्ष्मपक्ष्माक्षीं सुकेशी मृदुभाषिणीम् अपश्यतो मे सौमित्रे जीवितेऽस्ति प्रयोजनम् अयं हि दयितस्तस्याः कालो रुचिरकाननः कोकिलाकुलसीमान्तः दयिताया ममानग मन्मताया सम्भूतः वसन्तगुणवर्धितः अयं मां दक्ष्यति क्षिप्रं शोकाग्निर्न चिरादिव अपश्यतस्तां दयितां पश्यतो रुचिरद्रुमान् ममायमात्मप्रभवः भूयस्त्वम् उपयास्यति अदृश्यमाना वैदेही शोकं वर्धयतीह मे दृश्यमानो वसन्तश्च श्वेदसंसर्गदूषकः मां हि सा मृगशाभाक्षी चिन्ताशोकबलात्कृतं सन्तापयति सौमित्रे क्रूरचैत्रो वनानिलः अमी मयूरा शोभन्ते प्रनृत्यन्तस्ततस्ततः स्वैपक्षैः पवनोद्धूतैः गवाक्षैः स्फाटिकैरिव शिखिनीपि परिवृताः तयेते मदमूर्छिताः मन्मथाभिपरीतस्य मम मन्मथवर्धनाः पश्य लक्ष्मणनृत्यन्तं मयूरमुपनृत्यति शिखिनी मन्मथार्तैषा भर्तारं गिरिसानुषु तामेव मनसा रामं मयूरोऽप्युपधावति विदत्य रुचिरौ पक्षौ ऋतैरुपहसन्निव मयूरस्य वने नूनं रक्षसा न हृता प्रिया तस्मान्नृत्यति रम्येषु वनेषु सह कान्तया मम त्वयं विना वासः पुष्पमासेषु दुस्सहः पश्य लक्ष्मणसम्रागं दीर्घज्ञो निगदेष्वपि यदेषा शिखिनी कामात् भर्तारम् अभिवर्तते मामप्येवं विशालाक्षी जानकी जातसम्भ्रमं मतनेनाभिवर्तेत यदि नापहृता भवेत् पश्य लक्ष्मणपुष्पाणि निष्फलानि भवन्ति मे पुष्पभारसमृद्धानां वनानां शिशिराद्यये रुचिराण्यपि पुष्पाणि पादपानामधिश्रिया निष्फलानि महीं यान्ति समं मधुकरोत्करैः नदन्ति कामं मुदिताः शकुनासङ्गशक्कलम् आह्वयन्त इवान्योन्यं कामोन्मादकरामम वसन्तो यदि तत्रापि यत्र मे वसति प्रिया नूनं परवशा सीता साभिषोचत्यहं यथा नूनं न तु वसन्तोऽयं देशं स्पृशति यत्र सा कथं ह्यसितपद्माक्षी वर्तयेत् सा मया विना अथवा वर्तते तत्र वसन्तो यत्र मे प्रिया किं करिष्यति शुश्रोणि सा तु निर्भक्सिता परैः श्यामा पद्मफला साक्षी मृदुपूर्वाभिभाषिणी नूनं वसन्तमासाद्य परित्यक्ष्यति जीवितं दृढं हि हृदये बुद्धिः मम सम्प्रति वर्तते नालं वर्तयितुं सीता साध्वी मद्विरहं गता मयि भावो हि वैदेह्याः तत्त्वतो विनिवेशितः ममामि भावसीतायां
सर्वथा विनिवेशितः एष पुष्पवहो वायुः सुखस्पर्शो हिमावहः तां विचिन्तयतः कान्तां पावकप्रतिमो मम सता सुखमहं मन्ये यं पुरा सह सीतया मारुतस्य विना सीतां शोकं वर्धयते मम तां विनाशविहङ्गोऽसौ पक्षी प्रणदितस्तथा वायसपादपगतः प्रकृष्टमभिनर्दति एष वै तत्र वैदेह्याः विहः प्रतिहारकः पक्षी मां तु विशालाक्ष्याः समीपमुपनेक्ष्यति शृणु लक्ष्मणसन्नादं वने मदविवर्धनं पुष्पिताग्रेषु वृक्षेषु द्विजानामुपकूजतां विक्षिप्तां पवनेनैताम् असौ तिलकमञ्जरीं षट्पदः सहसाभ्येति मधोद्धूतामिव प्रियां कामिनाम् अयमद्यन्तम् अशोकशोकवर्धनः स्तपकै पवनोक्षिप्तैः तर्जयन्निव मां स्थितः अमी लक्ष्मण दृश्यन्ते चूदाकुसुमशालिनः विभ्रमो सिक्तमनसः साङ्गरागानरा इव सौमित्रे पश्य पम्पायाः चित्रासु वनराजिषु किन्नरा नरशार्दूल विचरन्ति ततस्ततः इमानि शुभगन्धीनि पश्य लक्ष्मण सर्वशः नलिनानि प्रकाशन्ते जले तरुणसूर्यवत् एषा प्रसन्नसलिला पद्मनीलोत्पलायुता हंसकारण्डवाकीर्णा पम्पा सौगन्धिकान्विता जले तरुणसूर्याभैः षट्पदाहतकेसरैः पङ्कजैः शोभते पम्पा समन्तादभिसंवृता चक्रवाकयुता नित्यं चित्रप्रस्थवनान्तरा मादङ्गमृगयूतैः च शोभते सलिलार्तिभिः पवनाहितवेगाभिः ऊर्मिभिर्विमलेम्बशी पङ्कजानि विराजन्ते ताड्यमानानि लक्ष्मण पद्मपत्रविशालाक्षीं सततं प्रियपङ्कजाम् अपश्यतो मे वैदेहीं जीवितं नाभिरोचते अहो कामस्य वामत्वं योगतामपि दुर्लभं स्मारयिष्यति कल्याणीं कल्याणतरवादिनीं शक्यो धारयितुं कामः भवेदभ्यागतो मया यदि भूयो वसन्तो मां न हन्यात् पुष्पितद्रुमः यानि स्मरमणीयानि तया सह भवन्ति मे तान्येवारमणीयानि जायन्ते मे तया विना पद्मकोशपलाशानि द्रष्टुं दृष्टिर्हि मन्यते सीताया नेत्रकोशाभ्यां सदृशानीति लक्ष्मण पद्मकेसरसंसृष्टः वृक्षान्तरविनिसृतः निःश्वास इव सीतायाः वादिवायुर्मनोहरः सौमित्रे पश्य पम्पायाः दक्षिणे गिरिसानुनि पुष्पितां कर्णिकारस्य यष्टिं परमशोभनाम् अधिकं शैलराजोऽयं धातुभिः सुविभूषितः विचित्रं सृजते रेणुं वायुवेगविघट्टितं गिरिप्रस्थास्तु सौमित्रे सर्वतः सम्प्रपुष्पितैः निष्पत्रैः सर्वतो रम्यैः प्रदीप्ता इव किंशुकैः पम्पातीररुहाच्छेमे संसक्ता मधुगन्धिनः मालती मल्लिका षण्डाः करवीरा च पुष्पिताः केतक्य सिन्धुवारा च वासन्त्यच्च सुपुष्पिताः माधव्यो गन्धपूर्णा च कुन्दगुल्मा च सर्वशः शिरिबिल्वा मधुका च वञ्जुला वकुलास्तथा चम्पकास्तिलका चैव नागवृक्षा सुपुष्पिताः नीपा च वर्णाश्चैव खर्जूरा च सुपुष्पिताः पद्मकाश्चोभशोभन्ते नीलाशोका च पुष्पिताः लोद्रा च गिरिपृष्ठेषु सिंहकेसरपिञ्जराः
अंकोला च कुरंटा च पूर्णका पारिभद्रकाः शूता पाटलयच्चैव कोविदारा च पुष्पिताः मुचुलिन्दार्जुनाश्चैव दृश्यन्ते गिरिसानुषु केतगोत्तालकाश्चैव शिरीषा शिंशबाधवाः शाल्मल्यकिंशुकाश्चैव रक्ताकुरभगास्तथा तिनिशानक्तमाला च चन्दनास्पन्दनास्तथा हिन्तालास्तिलकाश्चैव नागवृक्षाश्च पुष्पिताः पुष्पितान् पुष्पिताग्राभिः लताभिः परिवेष्टितान् द्रुमान् पश्येक सौमित्रे पम्पाया रुचिरान् बहून् बाधविक्षिप्तविटपान् यथासन्नान् द्रुमानिमान् लता समनुवेष्टन्ते मत्ता इव वरस्त्रियः पादपात् पादपं गच्छन् शैलाचैलं वनाद्वनं बाधी नैकरसास्वाद सम्मोदित इवानिलः केचित् पर्याप्तकुसुमाः पादपा मधुगन्धिनः केचिन्मुकुलसंवीताः श्यामवर्णा इवा बभुः इदं मृष्टमिदं स्वादु प्रफुल्लमिदमिद्यपि रागमत्तो मधुकरः कुसुमेष्वलीयते निलीय पुनरुत्पत्य सहसान्यत्र गच्छति मधुलुब्धो मधुकरः पम्पातीरद्रुमेष्वसौ इयं कुसुमसङ्गादैः उपस्तीर्णा सुखाकृता स्वयं निपतितैर्भूमिः शयनप्रस्तरैरिव विविधा विविधैः पुष्पैः तैरेव नकसानुषु विशीर्णैः पीतरक्ताः सौमित्रे प्रस्तराकृताः हिमान्ते पश्य सौमित्रे वृक्षाणां पुष्पसम्भवं पुष्पमासे हि तरवः संघर्षादिव पुष्पिताः आह्वयन्त इवान्योन्यं नगाषट्पदनादिताः कुसुमोत्तंसविटपाः शोभन्ते बहुलक्ष्मण एष कारण्डवपक्षी विगाह्य सलिलं शुभं रमते कान्तया सार्धं काममुद्दीपयन् मम मन्दाकिन्यास्तु यदिदं रूपमेवं मनोहरं स्थाने जगति विख्याताः गुणास्तस्या मनोरमाः यदि दृश्येद सा साध्वी यदि चेगवसेमहि स्पृहयेयं न शक्राय नायोध्यायैरघूत्तम न ह्येवं रमणीयेषु शाद्वलेषु तया सह रमतो मे भवेत् चिन्ता न स्पृहान्येषु वा भवेम् अमीहि विविधैः पुष्पैः तरवो रुचिरच्छदाः काननेऽस्मिन् विना कान्तां चित्तमुन्मादयन्ति मे पश्य शीतजलां क्षेमां सौमित्रे पुष्करायुतां चक्रभागानुचरितां कारण्डवनिषेवितां प्लवैक्रौञ्चैश्च सम्पूर्णां वराहमृगसेविताम् अधिकं शोभते पम्पा विकूजद्भिर्विहङ्गमैः दीपयन्तीव मे कामं विविधा मुदिता द्विजाः श्यामां चन्द्रमुखीं स्मृत्वा प्रियां पद्मनिपेक्षणाम् पश्यशानुषु चित्रेषु मृगीभिः सहितान् मृगान् मां पुनर्मृगशाभाक्ष्याः वैदेह्या विरहीकृतं व्यदयन्तीव मे चित्तं सञ्चरन्तस्ततस्ततः अस्मिन् सानुनिरम्येहि मत्तद्विजगणायुते पश्येयं यदि तां कान्तां ततः स्वस्ति भवेन्मम जीवेयं खलु सौमित्रे मया सह सुमध्यमां सेवते यदि वैदेही पम्पाया पवनं सुखं पद्मसौगन्धिकवहं शिवं शोकविनाशनं धन्या लक्ष्मणसेवन्ते पम्पोपवनमारुतं श्यामा पद्मफला साक्षी प्रिया विरहिता मया कथं धारयति प्राणान् विवशा जनकात्मजा किं नु वक्ष्यामि राजानं धर्मक्यं सत्यवादिनं सीताया जनकं पृष्टः कुशलं जनसंसदि या मामनुगता मन्तं पित्रा प्रस्थापितं वनं
सीता सत्पथमास्ताय क्वनु सा वर्तते प्रिया तया विहीनकृपणः कथं लक्ष्मण धारयेम् या मामनुगता राज्यात् भ्रष्टं विगतचेतसं तच्चार्वञ्चितपक्ष्माक्षं सुगन्धि शुभमव्रणम् अपश्यतो मुखं तस्याः सीदतीव मनो मम स्मितहास्यान्तरयुतं गुणवन्मधुरं हितं वैदेह्या वाक्यमतुलं कदा श्रोष्यामि लक्ष्मण प्राप्य दुःखं वने श्याम सा मामन्मथकर्षितं नष्टदुःखेव हृष्टेव साध्वी साध्वव्यभाषत किं नु वक्ष्यामि कौसल्याम् अयोध्यायां नृपात्मज क्व सा स्नुषेति पृच्छन्तीं कथं चातिमनस्विनीं गच्छ लक्ष्मण पश्य त्वं भरतं भ्रातृवत्सलं न ह्यहं जीवितुं शक्तः तामृते जनकात्मजाम् इति रामं महात्मानं विलपन्तमनाथवत् उवाच लक्ष्मणो भ्राता वचनं युक्तमव्ययं संस्तम्भ रामभद्रं ते मा शुच पुरुषोत्तम नेदृशानामतिर्मन्दा भवत्य कलुषात्मनां स्मृत्वा वियोगजं दुःखं त्यज स्नेहं प्रिये जने अतिस्नेहपरिष्वङ्गाद् वर्तिरार्द्राभितह्यते यदि गच्छति पातालं ततो ह्यधिकमेव वां सर्वदा रावणस्तावद् न भविष्यति राघव प्रवृत्तिर्लभ्यतां तावद् तस्य पापस्य रक्षसः ततो हास्यति वा सीतां निधनं वा गमिष्यति यदि यादि दिदेर्गर्भं रावणः सह सीतया तत्राप्येनं हनिष्यामि न चेद्दास्यति मैथिलीं स्वास्थ्यं भद्रं भजस्वार्य त्यज्यतां कृपणामधिः अर्थो हि नष्टकार्यार्थैः नायत्नेनाधिगम्यते उत्साहो बलवानार्य नाक्स्युत्साहात् परं बलं सोत्साहस्यास्ति लोकेषु न किञ्चिदपि दुर्लभम् उत्साहवन्तपुरुषाः नावसीदन्ति कर्मसु उत्साहमात्रमाश्रित्य प्रतिलप्स्याम जानकीं त्यज्यतां कामवृत्तत्वं शोकं सन्न्यस्य पृष्ठतः महात्मानं कृतात्मानम् आत्मानं नावबुध्यसे एवं सम्बोधितस्तत्र शोकोपगतचेतनः न्यस्य शोकं च मोहं च ततो धैर्यमुपागमन् सोऽभ्यधिग्रामदव्यग्रह तामचिन्त्य पराक्रमः रामः पम्पां सुरुचिरां रम्यां पारिप्लवद्रुमां निरीक्षमाणः सहसा महात्मा सर्वं वनं निर्जरगन्धरां च उद्विग्नचेता सह लक्ष्मणेन विचार्य दुःखोपहतप्रतस्ते तं मत्तमादङ्कविलासगामी गच्छन्तमव्यग्रमणा महात्मा स लक्ष्मणो राघवमिष्टचेष्टाः ररक्ष धर्मेण बलेन चैव तावृष्यमूकस्य समीपचारी चरन् ददर्शाद्भुतदर्शनीयं शाखामृगाणाम् अधिपस्तरस्वी विदत्रसेनैव विचेष्ट किञ्चित् सतौ महात्मा गजमन्दगामी शाखामृगस्तत्र चिरं चरन्तौ दृष्ट्वा विषादं परमं जगाम चिन्तापरीतो भयभारमग्नः तमाश्रमं पुण्यसुखं शरण्यं सदैव शाखामृगसेवितान्तं त्रस्ता च दृष्ट्वा हरयोऽभिजग्मुः मखौजसौ राघवलक्ष्मणौ तौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे रामविप्रलम्बावेशो नाम प्रथमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।